नामार्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणी विनायक। काशी की धरा से काशीपुत्र को बारंबार नमस्कार करता हूँ। आइए माता रिद्धि सिद्धि का ध्यान करते हैं। समस्त सर्वकार्य सर्वार्थ सिद्धि योग देने वाली और मन के वांछित फलों को स्वतः ही पूर्ण करने वाली माता रिद्धि सिद्धि को प्रणाम है। ये माता रिद्धि सिद्धि दसों दिशाओं से इस सिद्धमाला की रक्षा करें एवं इसका संपूर्ण फल मुझे प्रदान करें। रिद्धि सिद्धि, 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 रिद्धि सिद्धि। ये भगवती मेरा कल्याण करे। समझ जगत के पालनहार श्री वासुदेव, हे वासुदेव, दसों दिशाओं से इस बीज माला की रक्षा करें एवं इसका संपूर्ण फल मुझे प्रदान करें। हे वासुदेव, नमो भगवते वासुदेवाय, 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 वासुदेव मेरा कल्याण करें। बीजों के मंत्रों को समाहित करें, माला को पहन लें। हे माँ नौ दुर्गा, हे माँ राजराजेश्वरी, माँ कामाख्या, माँ दस विद्या, माँ त्रिपुर सुंदरी, माँ ललितेश्वरी को प्रणाम। सभी शक्तिपीठों को प्रणाम। समस्त ब्रह्मांड की मातृशक्ति को बारंबार प्रणाम। सिद्ध कुंजिका स्त्रोतम पहले संस्कृत में पढ़ते हैं फिर हिंदी में। शिववाचन देवी प्रयच्छामि कुंजिका स्रोतमुत्तमं येन मन्त्रप्रभावेन चण्डीजापः शुभो भवेत्। न कवचं नागला स्रोतं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च नन्यासो न च वार्चनं। कुंजिका पाठ मात्रेण दुर्गा पाठ फलं लभेत दिगंतरं देवी देवानामपि दुर्लभं गोपनीयं प्रयत्नेन शिवनिर् पार्वती मारणं मोहनं वश्यं स्तंभ उच्चाटनादिकं पाठ मात्रेण संसिद्ध्येत् कुंजिका स्रोतमुत्तमम्। ओम ऐं क्लीं चामुंडाय विच्चे ओम क्लौं हूं क्लीं जूं श ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं क्लीं चामुंडाय विच्चे ज्वलांग संग लं शं फट् स्वाहा। नमस्ते दुर्गन्ये नमस्ते मधुमर्दिनी नमः कैटिभारिण्ये नमस्ते महिषामर्दिनी नमस्ते सुभद्र च निशुम्भा सुर्गात्नी जागृतमी महादेवी जपम सिद्धं कुरुष्मे अहंकारी शिष्ट रूपा अहंकारी प्रतिपालिका क्लींकारी कामरूपिण्य बीजरूपे नमस्ते चामुंडा चंडघाती च कारी वरदानी विच्चे च अभयदानी नमस्ते मंत्ररूपिणी तां दिव्यं दुर्जटे पत्नी वामे मुं भागदेश्वरी करं करं क्रों कालिका देवी सांग सुमे शुभं कुरु ओंकार रूपिण्य झं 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 नादनी ब्राह्मण ब्रह्म भैरवी भद्रे भवानी नित्य नमो नमः कं चं टं तं पं यं शं विं दुं यं विं हं जं दिजाग्रम त्रुटे त्रुटे तम कुरु स्वाहा। पां पिं पुं पार्वती पुरुणा खां खिं खुं खेचरी तथा सांग सिंह सुं सप्तदेव मंत्र सिद्धं कुरु सुमे दंत कुंजिका सुतम मंत्र जागृत हेतवे भक्तिना गातव्यं गोप्तं रक्ष पार्वती यस्तु कुंजिका देवी हिनाम सप्ततिं पठेत् न तस्य जायते सिद्धिर्निरोधनं यथा। हे माता, अर्थ जानते हैं। भगवान शंकर जी ने पार्वती जी से कहा, हे देवी, मैं इस उत्तम कुंजिका स्त्रोत का वर्णन करता हूँ, जिस कुंजिका मंत्र के प्रभाव से ही चंडी अर्थात दुर्गा पाठ का पूर्ण फल प्राप्त होता है। कवच अर्गला किलक तीनों रहस्य देवी सूक्त रात्रि सूक्त प्रथम मध्यम उत्तम चरित्र के ध्यान न्यास पूजन आदि जो कि दुर्गा सप्तशती पाठ के लिए अत्यावश्यक है, ये सभी केवल कुंजिका स्रोत के पाठ मात्र से ही दुर्गा सप्तशती पाठ का फल प्राप्त होता है। हे देवी, ये कुंजिका स्रोत अत्यंत गोपनीय है एवं देवताओं के लिए भी दुर्लभ है। अतः हे पार्वती, अपने गुप्तांग के समान इसे गुप्त ही रखना चाहिए। इस कुंजिका स्रोत के पाठ मात्र से ही मारण मोहन वशीकरण स्तंभन तथा उच्चाटन आदि सभी कार्य सिद्ध होते हैं। शिव स्वरूपिणी मधु कैटभ नाशिनी महिषासुर घातनी और शुंभ निशुंभ नामक दैत्य को नष्ट करने वाली आपको नमस्कार है। हे महादेवी, आप मेरे जप को सिद्ध करें। आप ऐंग रूप से जगत की उत्पत्ति, हेंग रूप से पालन, क्लीम रूप से संहार करने वाली, चामुंडा रूप से चंडमुंड नामक दैत्य का वध करने वाली, यह स्वरूप से भक्तों को अभिष्ट वर देने वाली तथा विच्चे रूप से भय प्रदान करने वाली निर्माण मंत्र सर्व वाली है जगदम्बा, आपको नमस्कार है। धांग धिंधूंग स्वरूप धुर्जटी शंकर की पत्नी, वांग विमुंग स्वरूप वागवाणी की ईश्वरी सरस्वती, क्राम क्रीम क्रूम रूपणी कालिका, शांग सिंह सुं स्वरूपणी शांति देवी मेरा कल्याण करें। हुं हुं स्वरूप वाली हुंकार रूपणी देवी, जम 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 रूपणी जमनादिनी देवी तथा भ्राम भ्रीम भ्रूम स्वरूप वाली भैरवी भद्रा तथा भवानी, आपको बारंबार नमस्कार। पाम बिम भूम स्वरूपणी पार्वती पुरुणा खांग खिंग खूम रूपणी खेचरी तथा सांग सिंह सों स्वरूप वाली दुर्गा सप्तशती के समस्त मंत्रों की सिद्धि हे देवी मुझे प्राप्त हो, हे माँ मुझे प्राप्त हो। फलश्रुति क्या है सिद्ध कुंजिका स्रोत की? ये सिद्ध कुंजिका स्रोत के पाठ मात्र से ही दुर्गा सप्तशती के समस्त मंत्र सिद्ध होते हैं। हे पार्वती, इस गुप्त स्रोत का रहस्य नास्तिक अर्थात शास्त्र में श्रद्धालु जनों के लिए नहीं बताना चाहिए। हे देवी, जो इस कुंजिका स्रोत के पाठ बिना दुर्गा सप्तशती का पाठ करता है उसे अरण्य अर्थात जंगल में रोदन के समान सिद्धि प्राप्त नहीं होती, अर्थात उसका सप्तशती पाठ व्यर्थ होता है। इसलिए मैं कहता हूँ कि जब भी दुर्गा सप्तशती पढ़ें तो सिद्ध कुंजिका स्रोत भी अवश्य पढ़ें और माता से क्षमा स्रोत भी पढ़ें। दुर्गा द्वात्रिंशन् नाम वाला दुर्गा जी के 32 नाम। एक बार ब्रह्मा जी और सभी देवताओं ने मिलकर देवी की आराधना की, भक्ति की, जप किया, तप किया। भगवती प्रसन्न हुई। भगवती ने कहा, हे देवताओं, मैं प्रसन्न हूँ, इच्छित वर मांगिए। सभी देवताओं ने एक स्वर में कहा कि हे भगवती, आपने शुंभ निशुंभ महिषासुर जैसे राक्षसों का वध किया है। ऐसे हमारी अन्य कोई विशेष अभिलाषा नहीं है, लेकिन फिर भी जगत के कल्याण के लिए आप कोई मार्ग बताएं। भगवती ने कहा कि हे देवताओं सुनिए, जो भी मेरे नित्य 32 नामों का पाठ दुर्गा द्वात्रिंशन् नाम माला करता है उसके सर्व कार्य सर्वार्थ सिद्धि योग खुल जाते हैं और मैं स्वयं उसकी मनोवांछित इच्छाओं को पूर्ण करती हूँ। अतः हे देवताओं, मेरे उन 32 नामों को सुने। दुर्गा दुर्गर्ति शमनी, दुर्गा पद विनिवारणी, दुर्ग मच्छेदनी, दुर्ग साधनी, दुर्गनाशिनी, दुर्गतो द्वारणी, दुर्ग निहंत्री, दुर्ग मापहा, दुर्गम ज्ञानदा, दुर्ग दैत्यलोक दवानला, दुर्गमा दुर्गमालोका, दुर्गमात्म स्वरूपिणी, दुर्ग मार्ग प्रता, दुर्गम विद्या, दुर्गमाश्रिता, दुर्गम ज्ञान संस्थाना, दुर्गम ध्यान भाषिणी, दुर्गमोहा, दुर्गमगा, दुर्गमात स्वरूपिणी, दुर्गमासुर हंत्री, दुर्गमायुद्धारिणी, दुर्गमांगी, दुर्गमता, दुर्गमया, दुर्गमेश्वरी, दुर्ग भीमा, दुर्ग भामा, दुर्गभा, दुर्गधारिणी। नामावली मिमाम यस्तु दुर्गा या मम मानव पठेत सर्वभयान मुक्तो भविष्यति न संशय। जय मातेश्वरी, मातृशक्ति को नमन। माँ महाकाली, महासरस्वती, महालक्ष्मी, त्रिपुर सुंदरी, ललितेश्वरी, माँ कामाख्या, माँ नौ दुर्गा, माँ दस विद्या, दसों दिशाओं की जय, सभी शक्ति पीठों की जय, समस्त ब्रह्मांड की मातृशक्ति को प्रणाम। हे माता मेरा कल्याण करे, हे माँ मेरा कल्याण करे, हे माँ मेरा कल्याण करे। काशी में हम कहते हैं जय श्री राम, जय माँ गंगा, नमः पार्वती पते, हर हर महादेव। अगला ब्लॉग लेकर हम आपके समक्ष फिर आएंगे। काशी में केवल शिव शिव नाम करते हैं, दो बार शिव जी का नाम शिव शिव है। और भगवती का नाम भी ले आप राधा राधा, वासुदेव वासुदेव, विश्वेश्वर विश्वेश्वर, माता अन्नपूर्णेश्वरी, माता अन्नपूर्णेश्वरी, जनक नंदिनी जनक नंदिनी, हे माँ दुर्गा, हे माँ दुर्गा, हे माँ दुर्गा, हे माँ दक्षिणेश्वर काली, हे माँ दक्षिणेश्वर काली। अगला ब्लॉग लेकर हम आपके समक्ष फिर आएंगे। ऐसे ही गृहस्थ मार्ग के पूजा पाठ के लिए देखने के लिए आप बराबर देखते रहें। अगला ब्लॉग हम फिर बहुत ही जल्द आपके समक्ष लेकर आएंगे। आप सभी का कल्याण, कल्याणमस्तु, कल्याणमस्तु, कल्याणमस्तु। जय विश्वनाथ, जय वासुदेव, राधा राधा राधा।